नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः भ्वादिप्रकरणपाठे भवतां शमेषां स्वागतम् अस्ति। अद्य चतुःसप्तत्यधिकशततमः पाठः प्रारभ्यते। विगते पाठे छषहिंसायां झष आदान संवरणयोः इत्येतत्पर्यन्तं धातूनां रूपाणि निगदितानि। ततः अग्रे केषाञ्चित् धातूनां रूपाणि इदानीं निगद्यन्ते। तत्र भ्रक्ष भ्लक्ष अदने, अदनं भोजनम्, अदादिगणे प्रथमो धातुः अदभक्षणे वर्तते। भक्षणे अर्थे एतौ द्वौ धातु वर्तेते, भ्रक्ष धातुः भ्लक्ष धातुश्च। अनयोः रूपाणि उच्यन्ते। भ्रक्ष धातोः लटि भ्रक्षति भ्रक्षते, लिटि बभ्रक्ष बभ्रक्षे, लुटि भ्रक्षितासि भ्रक्षितासे, लृटि भ्रक्षिष्यति भ्रक्षिष्यते, लोटि भ्रक्षतु भ्रक्षताम्, लङि अभ्रक्षत अभ्रक्षत, विधिलिङि भ्रक्षेत भ्रक्षेत, आशीर्लिङि भ्रक्ष्यात भ्रक्षिशिष्ट, लुङि अभ्रक्षीत अभ्राक्षीत, अभ्रक्षिष्ट, लृङि अभ्रक्षिष्यत अभ्रक्षिष्यत। तथैव भ्लक्ष धातोः अपि भ्लक्षति भ्लक्षते, बभ्लक्ष बभ्लक्षे, भ्लक्षितासि भ्लक्षितासे, भ्लक्षिष्यति भ्लक्षिष्यते, भ्लक्षतु भ्लक्षताम्, अभ्लक्षत अभ्लक्षत, भ्लक्षेत भ्लक्षेत, भ्लक्ष्यात भ्लक्षिशिष्ट, अभ्लक्षित अभ्लाक्षित, अभ्लक्षिष्ट, अभ्लक्षिष्यत अभ्लक्षिष्यत। भक्ष इति मैत्रेयः। मैत्रेय नामकाः ये आचार्याः ते वदन्ति अदने अर्थे भक्ष धातुः अपि वर्तते। अत्र तन्मते भक्षति भक्षते, बभक्ष बभक्षे, भक्षितासि भक्षितासे, भक्षिष्यति भक्षिष्यते, भक्षतु भक्षताम्, अभक्षत अभक्षत, भक्षेत भक्षेत, भक्ष्यात भक्षिशिष्ट, अभक्षित अभाक्षित, नहीं अभक्षित इति एकमेव। अतो हि क्ष इति संयोगः, तस्मात् पूर्वः अकारः लघुः नास्ति, लघोः अकारस्य भवति वृद्धिविकल्पः। अभक्षित अभक्षिष्यत अभक्षिष्ट, अभक्षिष्यत अभक्षिष्यत इति रूपाणि। यथा भक्ष धातौ लुङि विकल्पेन वृद्धिर् भवितुं नार्हति लघुत्वाभावात्, तथैव भ्रक्ष भ्लक्ष अनयोः अपि धातुओः संयोगपूर्वकत्वात् अलघुत्वात् वृद्धिर्न भवति, एकमेव रूपं भविष्यति। अभ्रक्षीत अभ्लक्षीत, प्रमादेन रूपद्वयम् उक्तम्। अग्रे दास्री दाने, दास धातुः वर्तते दाने अर्थे। रूपाणि दासति दासते, ददास ददासे, दासितासि दासितासे, दासिष्यति दासिष्यते, दासतु दासताम्, अदासत अदासत, दासेत दासेत, दास्यात् दासिशिष्ट, अदासीत
अदाशिष्ट अदाशिष्यत अदाशिष्यत दाश्रिदाने अस्य रूपाणि उक्तानि। अग्रे अस्ति माह्री माने। अयमपि रिदित वर्तते, माने अर्थे वर्तते मानं प्रमाणं परिमाणं अनुमानम् उपमानं सर्वं मानं, मानं सर्वत्र वर्तते। सम्मानः तब माने अर्थे वर्तते माह धातु रिदित अस्य रूपाणि माहति माहते ममाह ममाहे माहितासि माहितासे माहिष्यति माहिष्यते माहतो माहताम अमाहत अमाहत माहेत माहेत माहियात माहिशिष्ट अमाहित अमाहिष्ट अमाहिष्यत अमाहिष्यत। ततः अस्ति गुहु संवरणे। संवरणे अर्थे सम्यक्तया वर्णम आवरणम संवरणम समावरणम। उदित गुह धातु वर्तते। उदित्वम इति विकल्पार्थम स्वरति सूति सूयति धूयूदितो वा इति सूत्रेण उदितः ये धातवः तेभ्यः परेषां वलाद्यार्धातुकानाम् इडागमो विकल्पेन भवति। तेन वलाद्यार्धातुक विषये रूपद्वयं भविष्यति। परस्मैपदात्मने पदभेदेन तो रूपद्वयं भवत्येव। अर्धातुकेषु लकारेषु ये प्रत्ययाः वलादयः सन्ति तत्र इर्विकल्पेन पुनः रूपद्वैविध्यं भविष्यति एवं च तत्र रूपचातुर्विध्यं भविष्यति। यथा लुटि तास विषये, लृटि लृङि स्य विषये, आशीर्लिंगी आत्मने पदे स्युडागम विशिष्ट लिंगादेश प्रत्यय विषये, लुङि सिज विषये। तर्हि अस्य धातोः रूपाणि वक्तव्यानि। तत्र सूत्रम् आगच्छति ऊदुपधाया गोः। सूत्रेऽस्मिन् त्रीणि पदानि सन्ति। ऊत् उपधायाः गोः। ऊत् इति प्रथमैकवचनान्तम्, उपधायाः इति षष्ठ्यैकवचनान्तम्, गोः धातुस्तु वर्तते गुह। तस्य पुगन्त लघुपधेन रूपं भवति गोः। कृतगुणस्य गुह धातोः अनुकरणम् इदं गोः इति। कृतगुणस्य अनुकरणं किमर्थं? गुणविषये एव अस्य सूत्रस्य प्रवृत्तिः यथा स्यात्। यत्र गुणः भवितुम् अर्हति तादृशे गुणनिमित्ते प्रत्यये परे सति इदं सूत्रं प्रवर्तते। यः प्रत्ययः गुणनिमित्तं न भवति तस्मिन् प्रत्यये सूत्रम् इदं न प्रवर्तते। तर्हि सूत्रस्य अर्थः भवति गुहः उपधायाः। गुहः इत्यत्र गुणविशिष्ट रूपस्य निर्देशने यत् कारणं तत्तु उक्तमेव। अतः गोः इत्यस्य अर्थः गुहः धातोः, गुह इति यो धातुः तस्य धातोः उपधायाः स्थाने, गुह धातोः उपधाकः उकारः, तस्य उकारस्य स्थाने ऊत् स्यात्। ऊकारः आदेशो भवति। उपधायां ह्रस्वः उकारः वर्तते, तस्य ह्रस्वस्य उकारस्य स्थाने अनेन सूत्रेण दीर्घः आदेशः क्रियते।
कुत्र भवति गुणहेतौ अजादौ प्रत्यये। अंगाधिकारे सूत्रमस्ति, तेन अंगेन प्रत्ययः आक्षिप्यते, सप्रत्ययः विशेष्य रूपतां धत्ते, प्रत्ययः विशेष्यः, तस्य विशेषणम् अचिष्णु धातु भ्रुवांगयोर्यङ्गुवौ इत्यतः अनुवृत्तम् अचि इति पदम्। सप्तम्यंत विशेषणतया तत्र तदादि विधिर्भवति, अतः अर्थो जायते अजादौ प्रत्यये। कीदृशे अजादौ प्रत्यये? यह प्रत्ययः गुणनिमित्तं स्यात्। गुणनिमित्तम् इति अर्थः कुतो लब्धः? गोहः इति गुणादेश विशिष्टस्य धातुरूपस्य निर्देशेन। अतः अर्थो जायते गुणहेतौ अजादौ प्रत्यये। किं भवति? धातोः उपधायाः उकारस्य स्थाने दीर्घः आदेशो भवति। कुत्र भवति? यत्र अजादिः प्रत्ययः गुणहेतुभूतः परः भवति तत्र। चतुर्षु सार्वधातुकेषु लकारेषु गुणहेतुः अजादिः प्रत्ययो वर्तते शप्, अतः शपि परतः चतुर्षु सार्वधातुक लकारेषु अनेन उकारस्य दीर्घादेशो भवति। अयं दीर्घादेशः गुणस्य अपवादः। उगन्तलघुपधत्वात् गुणः प्राप्तो भवति, तं गुणं बाधित्वा अनेन सूत्रेण उकारस्य स्थाने दीर्घादेशो विधीयते। किंच अन्यत्रापि गुणहेतवः अजादयः प्रत्ययाः भवितुम् अर्हन्ति। अन्यत्र कुत्र? लिटि लकारे परस्मैपदे एकवचन प्रत्ययाः तिप् सिप् मिपः एते पित्वात् कितो न भवन्ति, अतः एतेपि गुणहेतवः सन्ति। अजादयः अपि सन्ति। तिपः स्थाने अणल्, नलः अवशिष्यते अकारः, सिपः स्थाने थल्, तस्य इडागम पक्षे सोपि अजादिः इडागम पक्षे भविष्यति। मिपः स्थाने अपि नल्, तत्र अकारः, सोपि अजादिः। अन्ये ये प्रत्ययाः सन्ति ते गुणहेतवः न सन्ति। आत्मनेपदे तु लिटि कोऽपि प्रत्ययः गुणहेतुः नास्ति, अतः आत्मनेपदे तु न प्रवर्तते। परस्मैपदे अपि केवलम् एकवचने एव प्रवर्तते। अग्रे इडागम पक्षे लुटि लकारे तासः इडागमे अजादिः गुणहेतुः भवति। लृटि लकारे लृङि लकारे च इडागम पक्षे स्यः अजादिः गुणहेतुर्भवति। तथैव आशीर्लिङि आत्मनेपदे स्युडागम विशिष्टः यः लिङ्गादेशः सः गुणहेतुर्भवति। लुङि इडागम विशिष्टः सिच् गुणहेतुर्भवति। अतः तेषु परतः इदं सूत्रं प्रवर्तते। यदि इदं सूत्रं न स्यात् तर्हि गु धातोः लटि किं रूपं भवेत्? गोहति गोहते। अनेन सूत्रेण गुणं बाधित्वा उकारस्य ऊकारो विधीयते, तेन रूपं भवति गूहति गूहते। गु धातोः लटि परस्मैपदे प्रथम पुरुषैकवचने तिपि, आत्मनेपदे तौ प्रत्यये कर्तरि शप् इति शपि अनुबन्धलोपे शपि परतः पुगन्त लघुपधस्य च इति लघुपधत्वात् उपधायाः उकारस्य गुणे ओकारादेशे प्राप्ते तं बाधित्वा ऊदुपधाया गोहः इति सूत्रेण उकारस्य स्थाने ऊकारः आदेशो भवति। ऊकारादेशे
लघुपदो न भवति। अतः पुनः गुणस्य प्राप्तिः नास्ति। तेन रूपाणि भवन्ति। लटि गुहति गुहतः गुहन्ति, गुहसि गुहथः गुहतः, गुहामि गुहावः गुहामः। आत्मनेपदे गुहते गुहेते गुहन्ते, गुहसे गुहेथे गुहद्वे, गुहे गुहावहे गुहामहे। एकैकं रूपम् उक्तं गुहति गुहते इति। अग्रे लिटि लकारे रूपाणि वक्तव्यानि। उक्तमेव पूर्वं परस्मैपदे तिपि सिपि मिपि नलादेशे सिपः थलादेशे इडागमे एते प्रत्ययाः अजादयः गुणहेतवः सन्ति। अतः एतेषु परेषु उदुपधाया गुह इति सूत्रेण उपधायाः उकारस्य दीर्घः ऊकारः आदेशो भवति। अन्ये प्रत्ययाः परस्मैपदे गुणहेतवो न सन्ति। असंयोगाल् लिट् कित् इत्यनेन कित्वात् किङिति च इति निषेधात्। अतः तेषु इदं सूत्रं न प्रवर्तते। अतुषादिषु अस्य सूत्रस्य प्रवृत्तिर्न भवति। अतः लिटि परस्मैपदे रूपाणि भवन्ति। जुगूह जुगुहतु जुगुः, जुगूहिथ जुगुहतु जुगुह, जुगूह जुगुहिव जुगुहिम। एतानि रूपाणि इडागम पक्षे सन्ति। स्वरति सूति इति सूत्रेण इडागमः विकल्पे न भवति। ये बलादयः आर्धातुकाः सन्ति। थल ध्वम वहि महि एतेषाम् इडागम पक्षे एतानि रूपाणि भवन्ति। इडागमाभावे रूपम् अन्यदेव स्यात्। प्रथम पुरुषे तु त्रिष्वपि वचनेषु इडागमस्य प्रसंगः नास्ति। अतः प्रथम पुरुषे त्रिष्वपि वचनेषु तदेव रूपं जुगुह जुगुहतु जुगुः। मध्यम पुरुषे प्रथम एक वचने बहुवचने च थसः ध्वमश्च बलाद्यार्धातुकत्वात् इडागम पक्षे रूपम उक्तम, इडागमा भावे रूपम वक्तव्यम। किम रूपम भविष्यति इति। मध्यम पुरुषैक वचने इडागम पक्षे रूपम जुगुहिथ। इडागमा भावे किम स्यात्। इडा भावे जुगुह अग्रे थ इति वर्तते। इडागमा भावे अयं प्रत्ययः अजादिः नास्ति। अतः गुणहेतौ सत्यपि अजादित्वाभावात् उत्वं न प्रवर्तते। ततः किं भविष्यति, गुणः भविष्यति। उकारस्य गुणे ओकारे किं रूपं भविष्यति, जुगोह थ। अग्रे ढत्वादिकं कर्तव्यम्। हकारस्य होढ इति ढत्वे जुगोढ थ। ढकारात् परस्य थकारस्य झषस्तथोर्धोधः इति धकारादेशे जुगोढ ध। धकारस्य ष्टुनाष्टु इति ष्टुत्वे जुगोढ ढ। पूर्व ढकारस्य ढोढे लोपः इति लोपे किं रूपं जातं, जुगोढ। एवं च परस्मैपदे एव मध्यम पुरुषैक वचने थलि रूपद्वयं जातम्। इट् पक्षे जुगूहिथ, इडभावे जुगोढ। एवमेव मध्यम पुरुष बहुवचने ध्वमि अपि, ध्वम अपि बलादिः आर्धातुकः वर्तते। तस्यापि इडागम पक्षे तो रूपम उक्तम जुगुहिध्वम। इडागमा भावे जुगुः अग्रे
ध्वम वर्तते, ध्वम तु कित वर्तते, असंयोगाल लिट्कित इत्यनेन, अतः तस्मिन् परे गुणस्तु न प्रवर्तते। जुगुः ध्वम अस्ति, हकारस्य ढत्वम, धकारस्य ढत्वम, ष्टुत्वम, पूर्व ढकार लोकः लोपः, जुगु ध्वम, ततः ढ्रलोपे पूर्वस्य दीर्घोणः, उकारः अण वर्तते, अतः तस्य ढकार लोप निमित्ते ढकारे परे दीर्घो भवति। दीर्घे कृते किं रूपम, जुगूढ्वम। अत्र ऊत्वेन न, ऊकारादेशेन दीर्घो न, अपितु ढोढे लोपः इति ढकार लोपे कृते सति ढ्रलोपे पूर्वस्य दीर्घोणः इत्यनेन उकारस्य दीर्घादेश करणात् जुगूढ्वम इति रूपम्। अग्रे उत्तम पुरुषे एक वचने तु इटः प्रसंगो नास्ति, बलादिः नास्ति प्रत्ययः। द्विवचने वही प्रत्ययः वलादिः अस्ति, महिश्च वलादिः अस्ति। तत्र इडागम पक्षे रूपम उक्तम, किम रूपम उक्तम, मही मही नहीं, बस बस मस परस्मै पदे उच्यते इदानीम्, आत्मनेपदे तु अग्रे वक्ष्यते रूपम। द्विवचने वस, बहुवचने मस, एतौ प्रत्ययौ बलादिस्तः, बलादित्वात् इडागम पक्षे रूपम उक्तम। किम रूपम उक्तम, जुगुहि व जुगुहि म। इदानीम् इडागमा भावे रूपम वक्तव्यम्, इडागमा भावे जुगुः व जुगुः म इति रूपम्। एवं च परस्मैपदे मध्यम पुरुषैक वचने, मध्यम पुरुष बहुवचने, उत्तम पुरुष द्विवचने, उत्तम पुरुष बहुवचने च रूपद्वयं भवति। एवं च ते सर्वेपि प्रयोगाः सहैव वक्तुम् उचिताः। वदन्तु तान् सर्वान् प्रयोगान्। जुगुह, जुगुहतुः, जुगुहुः, जुगूहिथ, जुगोढ, जुगुहथुः, ध्वम कुतः आनीता, परस्मै पदस्य रूपाणि उच्यन्ते, किं भो अत्याहितं। परस्मै पदे आत्मने पदस्य ध्वमः प्रयोगः कृतः, तद्रूपं तु आत्मने पदे प्रयोक्ष्यते। इदं तु परस्मै पदस्य रूपाणि उच्यन्ते, तत्र तु तस्य आदेशः अह वर्तते, तस्य आदेशः अह वर्तते, अतः जुगुह इति रूपं भवति। परस्मै पदस्य रूपाणि उच्यन्ते, तो परस्मै पदे मध्यम पुरुषैक वचने थस्य स्थाने अ इति आदेशे किं रूपं भवति, जुगुह। अत्र उकारस्य दीर्घो न भवति, कस्मान् न भवति, गुणहेतुत्वाभावात्। अजादित्वेपि थकारस्य अकारः यः आदेशः सः गुणहेतुः नास्ति कित्वात्, अतः तत्र ऊत्वं न प्रवर्तते। किं रूपं भवति, जुगुह। पुनः वक्तव्यं, जुगुह, जुगुहतुः, जुगुहुः, जुगुहिथा, जुगोढ, रूपद्वयं, जुगुहिथा, जुगोढ, जुगुहथुः, जुगुहा, जुगुहा, जुगुहिव, जुगुहुव, जुगुहिमा, जुगुहुमा। एवं परस्मै पदे ध्वमः कुतः आनीतः, भवद्भिः अपि नोक्तं यत् ध्वम अत्र नास्ति, परस्मै पदस्य रूपाणि उच्यन्ते। अवगतं, परस्मै पदे कानि रूपाणि भवन्ति, पुनः एकवारम् उच्यतां स्पष्टीकरणाय।
जुगुह जुगुहतुः जुगुहुः जुगुहिथ जुगोढ जुगुहथुः जुगुह जुगुह जुगुहिव जुगुहुव जुगुहिम जुगुहुम एतानि रूपाणि परस्मैपदे साधितानि। इदानीम् आत्मनेपदे रूपाणि वक्तव्यानि। आत्मनेपदे के प्रत्ययाः सन्ति? बलाद्यार्धातुकाः येषाम् इडागमः विकल्पेन भविष्यति। मध्यम प्रथम पुरुषे तो नास्ति कश्चित् बलादिः। तस्य एषादेशो भवति। आताम् अजादिः अस्ति, झस्य इरादेशे सोपि अजादिरस्ति। मध्यम पुरुषे थासः स्थाने से इति आदेशे से इति बलादिः। मध्यम पुरुष बहुवचने अत्र ध्वं वर्तते। तस्य एत्वे टित आत्मनेपदानां टेरे इति द्वे इति बलादिः अस्ति। उत्तम पुरुषे द्विवचनं वहिः बहुवचनं महिश्च। एते चत्वारः प्रत्ययाः सन्ति। परस्मैपदे त्रयः प्रत्ययाः सन्ति बलाद्यार्धातुकाः। थल वहि महि। आत्मनेपदे चत्वारः सन्ति से द्वे वहे महे। एषु चतुर्षु प्रत्ययेषु रूपद्वयं भविष्यति। इडागम पक्षे एकं रूपम् इडागमाभावे च द्वितीयं रूपम्। अत्र कोऽपि प्रत्ययः पित नास्ति। सर्वेपि अपितः सन्ति। अपित्वात् कितः सन्ति। कित्वात् गुणहेतवो न भवन्ति। अतः कुत्रापि उत्वं न प्रवर्तते। तर्हि रूपाणि भवन्ति जुगुहे जुगुहाते जुगुहिरे जुगुहिषे। प्रथमम् इडागम पक्षे रूपाणि वक्तव्यानि। तदनन्तरम् इडागमाभाव पक्षे कानि रूपाणि भवन्ति इति साधयित्वा वक्ष्यन्ते। इडागम पक्षे रूपाणि उच्यन्ते। जुगुहे जुगुहाते जुगुहिरे जुगुहिषे जुगुहाते जुगुहिध्वे जुगुहिढ्वे धत्तु विकल्पेन विभाषेत। जुगुहे जुगुहिवहे जुगुहिमहे। एतानि रूपाणि इडागम पक्षे सन्ति। इडागमाभावे कुत्र कुत्र मध्यम पुरुषैकवचने से इत्यस्य यदि इडागमो न भवति तर्हि किं रूपम् अस्ति? जुगुह से। अत्र किं भविष्यति? हकारस्य होढः इति ढत्वं जुगुढ से। सकारे परे गुढ इत्यस्य बशः गकारस्य स्थाने भष् भावः। एकाचो बशो भष् झषन्तस्य स्ध्वोः भष् भावेन गकारस्य स्थाने घकारादेशे किं रूपं जातं? जुघुढ से। ढकारस्य स्थाने षढोः कः सि इति ककारादेशः। ककारात् परस्य सकारस्य आदेश प्रत्यययोः इति मूर्धन्यादेशः। क श योगे क्ष इति रूपं। तर्हि किं रूपं जातं? जुघुक्षे। रूपद्वयम्। इडागम पक्षे जुगुहिषे, इडागमाभावे जुघुक्षे। द्विवचने तो एकमेव रूपं जुगुहाते। बहुवचने इट् पक्षे रूपम् उक्तं। किं? जुगुहिध्ये जुगुहिध्वे जुगुहिढ्वे। इडागमाभावे किं रूपम् अस्ति? जुगुह द्वे। अत्रापि होढः इति ढत्वे द्वे परतः गकारस्य एकाचो बशो भष् इति भष् भावेन घकारः जुघुढ द्वे। धकारस्य ष्टुत्वं जुघुढ ढ्वे। ढोढे लोपः इति पूर्वढकारस्य लोपः जुघुढ्वे। किं रूपं जातं? जुगुढ्वे। जुगुहिध्वे जुगुहिढ्वे जुघुढ्वे इति रूपत्रयम्। उत्तम पुरुष द्विवचने बहुवचने च।
इडागम पक्षे रूपम उक्तम इडागमा भावे जुगुहुवहे जुगुहुमहे। एवं च आत्मने पदे सर्वाणि रूपाणि सहैव वक्तव्यानि। जुगुहे जुगुहाते जुगुहिरे जुगुहिषे जुगुक्षे जुगुहाते जुगुहिड्वे जुगुहिध्वे जुगुड्वे जुगुहे जुगुहिवहे जुगुहुवहे जुगुहिमहे जुगुह्महे। एवं च लिटः सर्वाणि रूपाणि उक्तानि। अग्रे एवमेव लुटि लकारे अपि सर्वाणि रूपाणि चतुर्विधानि भविष्यन्ति। परस्मैपदे इडागम पक्षे एकं रूपम इडागमा भावे द्वितीयं रूपम आत्मनेपदे इडागम पक्षे एकं रूपम इडागमा भावे द्वितीयं रूपम एवं चत्वारि रूपाणि भवन्ति। तावत् लुटः उदाहरणानि देयानि भवन्तः व्यग्राः सन्ति गन्तुं समयः निर्दिश्यते तथापि लुटः रूपाणि वक्तव्यानि। प्रथमं परस्मैपदे इडागम पक्षे रूपाणि वदन्तु। गुहिता गुहितारौ गुहितारः गुहितासि गुहितास्थः गुहितास्थ गुहितास्मि गुहितास्वः गुहितास्मः। इदानीम् इडागम पक्षे एव आत्मनेपदे रूपाणि। गुहिता गुहितारौ गुहितारः गुहितासे गुहितासाते गुहिताद्वे गुहिताहे गुहितास्वहे गुहितास्महे। एतानि रूपाणि इडागम पक्षे जातानि। इडागमा भावे उत्वं न भविष्यति, गुणः भविष्यति। गुणे कृते गोः ता हकारस्य होढः इति ढत्वं गोढता तकारस्य झषस्तथोर्धोधः इति धत्वं गोढधा धकारस्य ष्टुत्वं गोढढा पूर्वढकारस्य लोपः गोढा। तेन रूपाणि जातानि। गोढा गोढारौ गोढारः गोढासि गोढास्थः गोढास्थः गोढास्मि गोढासुवः गोढास्मः। आत्मनेपदे गोढा गोढारौ गोढारः गोढासे गोढासाथे गोढाद्वे गोढाहे गोढास्महे गोढास्महे भवति। अत्रैव पाठविरामो विधेयः। ओम शांति शांति शांति।